ऐश्वर्यमधुरं प्राप्स्यते भूतले पुमान् लोके तु भवेत् पूज्यः कवचेनावृतः पुमान् इदं तु देव्याः कवचं देवानामपि दुर्लभम् यः पठेत् प्रयतो नित्यं त्रिसन्ध्यं श्रद्धयान्वितः दैवी कला भवेत् तस्य त्रैलोक्येष्वपराजितः जीवेत् वर्षशतं साग्रम् अपमृत्युविवर्जितः नश्यन्ते व्याधयः सर्वे लूता विस्फोटकादयः स्थावरं जङ्गमं चैव कृत्रिमं चापि यद्विषम् अभिचाराणि सर्वाणि मन्त्रयन्त्राणि भूतले भूषणाख्येचराश्चैव जलजाश्चोपदेशिकाः सगजाकुलजामाला डाकिनीशाकिनी तथा अन्तरिक्षजराघोरा डाकिन्यश्च महाबलाः ग्रहभूत नश्यन्ति दर्शनात् तस्य कवचे हृदि संस्थिते मानोन्नतिर्भवेद्राज्ञस्तेजो वृद्धिकरं परम् यशसा वर्धते सोऽपि कीर्तिमण्डितभूतले जपेत् सप्तशतीं चण्डीं कृत्वा तु कवचं पुरा यावद्भूमण्डलं धत्ते शशैलवनकाननम् तावत्तिष्ठति मेदिन्यां सन्ततिः पुत्रपौत्रिकी देहान्ते परमं स्थानं यत्सुरैरपि दुर्लभम् प्राप्नोति पुरुषो नित्यं महामायाप्रसादतः लभते परमं रूपं श्रियेण सह मोदते इति देव्याः कवचं सम्पूर्णम् अथर्वणस्तोत्रम् ॐ जयन्ती मङ्गलाकाली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वधा नमोऽस्तु ते जयत्वं देवि चामुण्डे जय भूतात्तिहारिणी जय सर्वगते देवी कालरात्रि नमोऽस्तु ते मधुरैटवविद्रावि विधातृवरदे नमः रूपं देहि जयं देहि यशो देहि दिशो दहि महिषासुरनिर्नाशि भक्तानां सुखदे नमः रूपं देहि जयं देहि यशो देहि दिशो दहि रक्तबीजवधे देवी झण्डमुण्डविनाशिनी रूपं देहि जयं देहि यशो देहि द्विषो दहि शुम्भस्यैव निशुम्भस्य धूम्राक्षस्य च मर्दिनी रूपं देहि जयं देहि यशो देहि द्विषो दहि वन्दितान्ध्रियुगे देवी सर्वसौभाग्यदायिनी रूपं देहि